दशकं 15 श्लोकास् 4, 5, 6 विमलमति रूपात्यैः ताबदुलु रूपात्यैः आसनाद्यैर्मदङ्गम् आसनाद्यैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् विमलमतितिरुपात्तैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं श्रीलयेतानुवेलं कपिलतनुरितित्वं देवहूत्यैन्यगादीः रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरितित्वं देवहूत्यैन्यगादीः विमलमतिरुपात्यैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं श्रीशीलयेतानुवेलं कपिलतनुरितित्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि कीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरितित्वं देवहूत्यैन्यगादीः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरितित्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघा प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरितित्वं देवहूत्यैन्यगादीः अहह बहुल हिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनु पुष्णन् स्त्रीजितो बाललाली अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरितित्वं देवहूत्यैन्यगादीः विशतिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरितित्वं देवहूत्यैन्यगादीः विमलतिरुपात्तैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरितित्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघा प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरितित्वं देवहूत्यैन्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं
प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः।